व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य तृतीयाध्यायस्य तृतीयपादस्य व्याख्यानं प्रचलति। अद्य रोगाख्यायां णबुलबहुलम् इति सूत्रस्य व्याख्यानं भवति। तत्र विचारः प्रवर्तते काशिकारीत्या पूर्वम्। एतत्सूत्रस्य अर्थोऽपि तत्र विहितः अस्ति। रोगाख्यायां गम्यमानायां धातोर्बहुलं णबुल प्रत्ययो भवति तिन्नादीनाम् अपवादः। अत्र स्त्रियाम् इत्यर्थे भवति णबुल प्रत्ययोऽपि अनेन सूत्रेण। यदा रोगः अर्थः गम्यमानः भवति तदा कस्मादपि धातोः णबुल प्रत्ययो भवति भावे तिन्नादीनाम् अपवादः। आख्याग्रहणं रोगस्य चेत् प्रत्ययान्तेन संज्ञा भवति। अर्थात् णबुल प्रत्ययान्तः शब्दः यदा कस्यचित् रोगविशेषस्य वाचको भवतु नाम। बहुलग्रहणं व्यभिचारार्थं। बहुलग्रहणम् अत्र वर्तते व्यभिचारार्थं। यतोहि कुत्रापि रोगभिन्नेऽपि अर्थे तस्य प्रवृत्तिः दृश्यते। यथा प्रच्छर्दिका प्रवाहिका इति यत्र। तो प्रच्छर्दिका प्रवाहिका इति यः शब्दः वर्तते तत्र प्रच्छदिका शब्दः छैर्दबमने धातोः बमि मुहुर्मुहुः प्रवाहयति। तत्र अतः छर्दबमने धातोः अत्र प्रच्छर्दिका यत्र वमनादिक्रिया भवति तस्मिन् अर्थे तस्य रोगस्य अर्थे प्रच्छर्दिका इत्यस्य प्रयोगः भवति। एवं मुहुर्मुहुः प्रवाहयति प्रवर्तयति इति गृहिणी प्रवाहिका। यत्र वारं वारं तत्र किं नाम धेयं तत्र पुरुषोत्सर्गः तरलरूपेण भवति कदाचित् कस्यचित्। तदेव तत्र मुहुर्मुहुः प्रवाहयति प्रवर्तयति गृहिणी इति प्रवाहिका। एवं विचर्चिका। चर्च अध्ययने प्रत्योत्सर्गाभ्यां रोगप्रतीतिः भवति। पामा विचर्चिका रोगविशेषः। एवं न च भवति शिरोर्तिः। शिरोवेदना इत्यर्थे शिरोर्तिः इति भवति। अत्र क्तिन् प्रत्ययः एव जायते। धात्वनिर्देशे णबुल वक्तव्यः। धात्वर्थनिर्देशे णबुल प्रत्ययः भवति। यथा आशिका शायिका वर्तते। एवं इकस्तपौ धातुनिर्देशे इति वक्तव्यम्। धातुनिर्देशविषये तत्र इक् प्रत्ययान्तस्य तिप् प्रत्ययान्तस्य प्रयोगः भवति। यथा विधिः छिदिः पचति पठति। अत्र विधिः छिदिः अत्र इक् प्रत्ययः वर्तते धातुनिर्देशाय। पचति पठति इति तिप् प्रत्ययः वर्तते। वर्णात्कारः वर्णनिर्देशे अत्र कार इति प्रत्ययः भवति। निर्देशे इति प्रकृतम्। इकस्तिपौ धातुनिर्देशे इति वक्तव्यम् इत्यस्मात् धातुनिर्देशे इत्यस्य अनुवृत्तिर्भवति इत्यस्मात् वार्तिकात्। तेन वर्णात्कारः अर्थात् वर्णनिर्देशविषये अत्र वर्णवाचकात् शब्दात् कार प्रत्ययः भवति। तेन अकारः इकारः एवं रूपेण एतेषां व्यवस्था वर्तते। एवमेव अन्येपि वार्तिकविशेषाः सन्ति ये प्रत्ययविशेषं विदधति। यथा रादिफः रकारात् इप प्रत्ययः वर्णवाच्यर्थे मर्थवतच्छः तत्र मत्वर्थशब्दः छः प्रत्ययः भवति मत्वर्थीयः। इणजादिभ्यः तत्र इण अज धातुभ्यः अत्र इणजादिभ्यः अत्रापि इ प्रत्ययः भवति। तेन आदिः आतिः आदः
आदः इति भवति। इक कृष्यादयः कृष्यादि धातुभ्यः इक प्रत्ययः होतेन कृषि किरिः इति रूपं जायते। तो एवं आदिः एवं रूपेण अत्र एते प्रयोगाः अत्र साधिताः सन्ति एतस्मिन् सूत्रे काशिकाकारेण। अधुना अत्र भाष्यविषये तत्र वयं विचारयामः। रोगाख्याम् अडौल् बहुलम् इति सूत्रस्य व्याख्यानं जातमेव काशिकादृशा। अद्य अर्थविशेषविषये अत्र किमपि चिन्तनं भाष्यकारस्य नास्ति। तत्र पृथक्तया यानि वार्तिकानि निर्दिष्टानि तेषां विषये एव अत्र भाष्यकारोऽपि विचारं विदधाति। धात्वनिर्देशेडौल् इति प्रथमं वार्तिकं वर्तते। धात्वनिर्देशेडौल् प्रत्ययः वक्तव्यः धात्वर्थनिर्देशः भवति। यथा कानाम् आसिका अन्येषु ईहमानेषु एवं रूपेण अत्र आसिका इति प्रयोगः दत्वा धात्व एवं का नाम शायिका अन्येषु अधीयानेषु। एवं अत्र धात्वनिर्देशविषये अत्र आस धातोः प्रत्यय कृते सति आसिका एवं शींग धातोः लौल् प्रत्यय कृते सति शायिका इति रूपं भवति। यथा पूर्वं निर्दिष्टम् आसीत् यत् एतदपि सूत्रं तत्र स्त्र्यर्थे एव प्रत्ययः अतएव अत्र टापादिकार्ये कृते सति अत्र शायिका आसिका इत्यादि प्रयोगाः सिद्ध्यन्ति। इकस्तिपौ धात्वनिर्देशे इकस्तिपौ एत्येतौ प्रत्ययौ धातु निर्देशे वक्तव्यः। धातोः निर्देशः यत्र क्रियते तदा तत् इक् प्रत्यान्तत्वेन तिब् प्रत्यान्तत्वेन कर्तुं शक्यते। यथा पचेर्ब्रूहि पचतेर्ब्रूहि अत्र पच धातु विषये कथयतु एवं रूपेण अत्र पचेर्ब्रूहि पचतेर्ब्रूहि पचेः इति तत्र इगन्तः पचतिः इति तिबन्तः एवं रूपेण अत्र विचारः भवति। एतस्मिन् विषये तत्र प्रदीपकारः किञ्चित् विचारयति। बहुलवचनाच्च क्वचित् न भवति। बहुलवचनाच्च क्वचित् न भवति। यथा स्तिपाश्चित् करणात् अकर्तृवाचिन्यपि तस्मिन् शवादयो भवन्ति। यगपि क्वचित् भवति। यथा विभाषा लीयते इति अत्र लीयते इत्यत्र यक् प्रत्ययो विहितः वर्तते। अत्र लीलिङ्गोर् यकास्तिपि निर्देशः कृतः वर्तते। शनि तु लिङ् एव ग्रहणं न लिनाते। शन विषये तत्र लिङ् धातोः ग्रहणं भवति तत्र लि धातोः ग्रहणं भवति। एवं अत्र विचारः कश्चन समागतः। इत्थम् अत्र अयं विचारः भवति। अग्रे तत्र वर्णात्कारः इति वार्तिकं वर्तते। वर्णात्कार प्रत्ययो भवति अकारः एवं रूपेण अत्र विचारः सञ्जातः। एतस्मिन् विषये कैयटस्य चिन्तनं किमपि नूतनं वर्तते। कैयटः कथयति वर्णवाचिनः वर्णानुकरणात् इत्यर्थः। वर्णवाचिनः अर्थात् वर्णानुकरणात् यत्र वर्णानाम् अनुकरणं वर्तते तत्र अकारः इकारः वर्तते। बहुलवचनात् क्वचित् न भवति अस्य चौ इत्यादि यथा तथा क्वचित् वर्णसमुदायानुकरणात् वर्णसमुदायानुकरणमपि भवति तथा एवकारः। कारप्रत्ययस्य ककारस्य इति संज्ञा प्रयोजनाभावात् न। कारप्रत्ययस्य अत्र लशक्वत्तदिते इति सूत्रेण इति संज्ञा कथं न भवति प्रयोजनाभावात्। तस्य कित् करणस्य किं प्रयोजनमस्ति कृत्वा न भवति। ननु करणं कारः अस्य कारः अकारः इत्येवं सिद्ध्यति। किमर्थं तत्र कारप्रत्ययः नैतदस्ति। एवं हि विज्ञायमाने अकारकरणम् इत्यादि न सिद्ध्यति। अकारकरणम् इति प्रयोगः न भवितुमर्हति। कारप्रत्ययस्य कृदतिङ् इत्यधिकारात् धात्वविहितत्वेपि कृत्संज्ञा। यद्यपि यत्र कारप्रत्ययः कृदतिङ् इत्यस्य अधिकारे वर्तते किन्तु धातोः विहितः नास्ति अयं कारप्रत्ययः तथापि एतस्य तत्र धातु इत्यधिकारे विहितत्वात् एतस्य कृत्संज्ञा भवति। ततः तदन्तस्य प्रातिपदिकात् विभक्त्युत्पत्तिः तदन्त प्रातिपदिकात् अकारः इकारः उकारः इत्यत्र विभक्त्युत्पत्तिर्भवति। तो इत्थम् अयं वर्णात्कारः इति विषये कैयटस्य चिन्तनं वर्तते।
अग्रे तत्र तथैवार्तिकं यद्वार्तिकम् अग्रे व्याख्यातं वर्तते यदरादिभः अत्र एतस्मिन् विषये किमपि नूतनं वर्तते उद्योतकारस्य चिन्तनं। यथा अत्र कैयटः कारप्रत्ययस्य कृत्यङ् इत्यादिकारात् धात्वविहितत्वे कृतसंज्ञा भवति इति अत्र विचारं स्वीयम् अत्र प्रकटितवान्। अत्र नागेशभट्टः कथयति बाहुलकादित्यन्ये, अर्थात अत्र कृत संज्ञा बाहुलकात् भवति, किन्तु इत्थं करणं न शोभते नागेशभट्टस्य, यतोहि यद्यपि बाहुलका तत्र क्वचित् विभासः क्वचिदन्यदेव अन्यदेव इति कृत्वा तथा भवितुमर्हेत्, किन्तु बहुलग्रहणम् अत्र संज्ञाविषये नास्ति, अपितु प्रत्ययविषये वर्तते। अतः कृतसंज्ञा एतस्य तत्र बाहुलकात् इति स्वीकारे अत्र कार्यप्रत्ययान्तम् आदाय कृतसंज्ञाकरणे अधिकं शोभनं वर्तते। कृदतिङ् इत्युक्ते तत्र धातुः इत्यधिकारे विहितः तिङ् भिन्नः प्रत्ययः कृतसंज्ञा स्यात् इति भवति। अत्र यद्यपि अत्र धातोर्विहितत्वं तु नास्ति, किन्तु धात्वधिकारे कार्यप्रत्ययस्य विधानं वर्तते इति कृत्वा अत्र कृतसंज्ञा भवितुम् अर्हति। अत्र कैयटस्य चिन्तनम् अधिकं रुचिकरं वर्तते, तर्कसङ्गतं। रादिफः रादिफो वक्तव्यः, रात् रकारात् इफ इति प्रत्ययः भवति, अत्रापि तथैव अनुसन्धेयं। यद्यपि अत्र रकारः कश्चन प्रत्ययः नास्ति, तस्मात् अत्र इफ प्रत्ययः वर्तते, तेन रेफ इति शब्दः निष्पद्यते। अत्र धातोः अधिकारे रेफ इति तत्र इफ इति प्रत्ययविहितत्वात् एतस्यापि कृतसंज्ञा भवति। मत्वर्थात् छ वक्तव्यः एवं मत्वर्थीयः। अत्र मत्वर्थ शब्दात् अत्र छ प्रत्ययः भवति। अत्र अकारलोपः जायते, अकारलोपस्तु अत्र अभावेपि, यद्यपि अत्र अकारलोपः न भवति, तत्र यसेति च उत्सरेण तद्धिते तत्र यकारे तद्धिते च परे एव रूपेण तत्र अत्र तद्धित प्रत्ययः नास्ति, अपि तु कृत् प्रत्ययः वर्तते, अतः अकारलोपः न भवितुमर्हति। तत्र अकारलोपस्तु अत्र अभावत्वे भाष्यकार बहुवचनात्, भाष्यकारवचनात् अथवा बहुलग्रहणात् तत्र अकारस्य लोपः तत्र कर्तुं शक्यते इति अत्र भाष्यकारः व्याख्याति। नहीं, वार्तिककारः नारायण प्रदीपकारः एवं भूतं तत्र व्याख्यानं विदधाति। एतस्मिन् विषये एवं अत्र विचारः वर्तते। अग्रे तत्र वार्तिकमस्ति इणजादिभ्यः, अर्थात इण अज इत्यादि धातुभ्यः अपि नहीं अजादिभ्यः धातुभ्यः अपि इण प्रत्ययः भवति। यथा आजिः आतिः आतिः, अज धातोः आजिः, अत धातोः आतिः, अद धातोः आदिः इति रूपं भवति, इण प्रत्ययः कृष्यते। अजादिगण पठितेभ्यः धातुभ्यः तत्र इण प्रत्ययः भवति धातु निर्देशे। इय वपादिभ्यः वपादि धातुभ्यः धातु निर्देशे इय प्रत्ययः भवति, यथा वापि वासिः वातिः इति। इक कृष्यादिभ्यः कृष् प्रवृत्तिभ्यः धातुभ्यः अत्र धात्वर निर्देश विषये अत्र इक प्रत्ययः भवति, यथा कृषिः किरिः गिरिः। एवं संपदादिभ्यः किप् संपदादि धातुभ्यः अत्र क्युप प्रत्ययः वक्तव्यः, यथा संपत् भियत् भियत् विपत् आपत् परिषत्। एवं रूपेण एतस्य रोगाख्यायां बहुलम् इति सूत्रस्य व्याख्यानं सम्पन्नं भवति। कृत्यल्युटो बहुलम् इति सूत्रम् अग्रे वर्तते। कृत्यल्युटो बहुलम् इति सूत्रस्य व्याख्यानविषये तत्र काशिकाकारः किं वक्ति तावत् वयं विचारयामः। काशिकाकारः कहति यत्र भावे अकर्तरि च कारके इत्यस्यापि निवृत्तिः वर्तते। भावे इत्यस्यापि निवृत्तिर्नास्ति स्थितिर्नास्ति, अकर्तरि च कारके इत्यस्यापि स्थितिर्नास्ति, अर्थात् एतत् सूत्रद्वयम् अत्र नानुवर्त्यते। अत्र एतत् सूत्रस्य अर्थः भवति कृतसंज्ञकाः प्रत्ययाः ल्युट् च बहुलम् अर्थेषु भवन्ति। बहुलम् अर्थे यत्र विहितास्ततो अन्यत्रापि भवन्ति इत्यर्थः। यथा भावकर्मणो कृत्याः विहिताः कारकान्तरे भवति स्नानीयं चूर्णं दानीयो ब्राह्मणः, अर्थात् अत्र यथा स्नानं
स्नीयते अनेन इति स्नानीयम् एवं दीयते यस्मै इति दानीयः एवं करणाधिकरणयोः भावे च लुट् अतः करणे अधिकरणे भावे च लुट् प्रत्यय होति अन्यत्रापि भवति यथा आसेचनम् आश्रावणं राजभोजनाः शालयः राज तत्र राजाच्छादनानि वासांसि प्रस्कन्दनं प्रतपनम् एवं अत्र ल्युट् प्रत्ययस्य स्थितिः सर्वत्र दृश्यते। तत्र विविधेषु अर्थेषु बहुलग्रहणात् अन्येपि कृतः यथा प्राप्तं विधेयं व्यभिचरन्ति। बहुलग्रहणात् अन्येपि प्रत्ययः कृतः कृतः अर्थात् कृत्यन्त्वात् यथा प्राप्तम् अभिधेयं व्यभिचरन्ति यथा पादाभ्यनुते पादहारकः गले चोष्यते इति गले चोपकः एवं अत्र एते प्रयोगाः अत्र काशिकाकारेण दर्शिताः वर्तन्ते। अधुना पश्यामस्तावत् भाष्यग्रन्थं भाष्ये कीदृशः विचारः आगतः। भाष्यकारस्तु केवलम् एकमेव वार्तिकं प्रस्तूय अत्र व्याख्याति यथा कृतो बहुलं पादहार कार्याद्यर्थम अर्थात कृतः बहुलं वक्तव्यं कृत प्रत्यय बहुल अर्थे वक्तव्यो भवति। किमर्थं यथा पादहारकाद्यर्थम अर्थात पादहारकः इत्यादि प्रयोगः तत्र सिद्ध्यन्तु एतदर्थम् अत्र वर्तते। पादाभ्यां ह्रियते इति पादहारकः गले चोष्यते इति गले चोपकः शवोऽग्निनाधास्यमानेन श्वः सोमेन वक्ष्यमाणेन एवं रूपेण अत्र एते प्रयोगाः वर्तन्ते। यदा पादहारकः प्रयोगः वर्तते एवमेव तत्र अन्येषां वर्तते। सर्वे अत्र सन्तुष्टाः वर्तन्ते एतस्मिन् विषये। अत्र यथा अत्र पादाभ्यां ह्रियते इति विषये तत्र पादपूर्वक ह्री धातोः अनेन अत्र ढवुल् प्रत्ययः भवति पादहारकः इत्यत्र। एवं गले चोष्यते गले च ढवुल् प्रत्ययः भवति बाहुल्कात्। शोऽग्निना आधास्यमानेन श्वः सोमेन यक्ष्यमाणेन अत्रापि शो अग्निन आधास्यमानेन आधास्यमान अत्र शानच प्रत्ययः भक्ष्यमाण अत्रापि शानच प्रत्ययः। एवं अत्र तादृशः विचारः अत्र सम्पन्नः। अग्रे सूत्रं वर्तते गोचर संचर वह ब्रज व्याजापन निगमाश्च इति सूत्रं वर्तते। कोऽर्थः एतस्य सूत्रस्य एतस्मिन् विषये तत्र तावत् पूर्वम् अत्र काशिकाकारः किं विचारयति सूत्रेऽस्मिन् तत्र वयं विचारयामः। वार्तिककारः कथयति गोचर संचर वह ब्रज व्यजापण निगम एते शब्दाः घ प्रत्ययान्ताः निपात्यन्ते। एवं अत्र एतत् सूत्रस्य अर्थः गोचरादयः शब्दाः घ प्रत्ययान्ताः निपात्यन्ते। पूर्वस्मिन्नेव अर्थे अर्थात यस्मिन् अर्थे लुटो बहुलम् इति सूत्रं कार्यं विदधाति तस्मिन्नेव अर्थे हलश्च इति घायं वक्ष्यति। अग्रे तत्र हलश्च इति सूत्रेण घ प्रत्ययस्य विधानं भवति। एतत् सूत्रं घ प्रत्ययस्य विधानं वदति यतोहि इतः पूर्वं तत्र पुंससंज्ञायां घ प्रायण इति सूत्रं वर्तते तस्मात् घ इत्यस्य अनुवृत्तिर्जायते। गावश्चरन्ति अस्मिन् इति गोचरः संचरन्ते अनेति संचरः वहन्ति तेन वहः व्रजन्ति तेन व्यजः निपातनार् व्यजय घयपोः इति सूत्रात् विभावो न भवति। एत्य तस्मिन्नापणान्ते इत्यापणः इत्यत्र आपणः इति प्रयोगः वर्तते। एवं निगच्छन्ति तस्मिन् इति निगमः। एवं चकारः अत्र अनुक्त समुच्चयार्थः
यथा कष धातुः निकष धातुः अत्रापि घञ् प्रत्ययः भवति। इत्थम् अत्र एतस्य सूत्रस्य विषये अग्रे तत्र चिन्तनं जायते यत् अत्र वहन्ति ते व्रजन्ति तेन व्यजः निपातनात् व्यजेर्घञपोः इति विभावः अत्र न भवति। इत्यस्मिन् आपणान्त इत्यापणान् निगच्छन्ति इति निगमः चकारोत्तरं से यथा पूर्वमुक्तं कषः निकषः तेन एतौ प्रयोगौ सिद्ध्यतः। अत्र अग्रे भाष्ये कीदृशः विचारः अत्र वयं विचारयामः। भाष्यकारस्तावत् विचारयति गोचरादीनाम् अग्रहणं प्रायवचनात्। गोचरादीनां ग्रहणं शक्यम् अकर्तुम् एतावेतेषां आवश्यकता नास्ति। तर्हि घञ् कस्मात् न भवति? प्रायवचनात्। प्रायेण इत्युक्तं वर्तते। तो प्रायः इत्युक्ते प्राय इत्यनेन अत्र घ प्रत्ययस्य विधानं न भवति। तेन अत्र विधानार्थम् एवं वर्तते प्रायवचनात् यथा कषः निकषः इति प्रायवचनात् घञ् न भवति। एवं अत्र विचारः सञ्जातः। अग्रे सूत्रं वर्तते हलश्च। हलश्च इति सूत्र विषये काशिकाकारः विचारयति पुंस संज्ञां करणाधिकरणयोश्च इति सर्वम् अनुवर्तते। पुंस संज्ञां घः प्राण इत्यपि अनुवर्तते। करणाधिकरणयोश्च इत्यपि सूत्रम् अनुवर्तते। एवं हलन्ताद् धातोः करणाधिकरणयोर् घञ् प्रत्ययो भवति इति एतत्सूत्रस्य अर्थः सम्पद्यते। एतत्सूत्रं घ प्रत्ययस्य अपवादः तेन लेखः वेदः वेष्टः बन्धः मार्गः अपामार्गः विमार्गः एते प्रयोगाः अत्र सिद्ध्यन्ति। भाष्ये तावत् हलस्य इति सूत्रविषये कीदृशः विचारः वर्तते वयं विचारयामः। घञ् विधौ अवहाराधारावायानामुपसंख्या। घञ् विधौ अवहार आधार आवाय एतेषां शब्दानां सिद्धा साधुत्वं स्यात् तथा विधेयम्। घञ् विधौ अवहाराधार वायानाम् उपसर्ग उपसंख्यानं कर्तव्यम्। अत्र तथा तत्र विचारः भवेत्। अतः अत्र तेषाम् उपसंख्यानं स्यात्। घञ् विधौ आहाराधारवायानाम् उपसंख्यानं कर्तव्यम्। अवह्रियन्ते अस्मिन् इति अवहारः आध्रियते अस्मिन् इति आधारः। एवम् अत्र एति एतस्मिन् अवन्ति इत्यादौ आवायः एवं अर्थः एतस्य निर्दिष्टाः सन्ति। अग्रे तत्र विचारः भवति। सूत्रं वर्तते उदङ्को नुदके। उदङ्को नुदके इति सूत्रस्य विषये तत्र भाष्यग्रन्थे कीदृशः विचारः। अत्र यथा पूर्वमुक्तं हलस्य इति विषये तत्र अधिकः विचारः नास्ति। अवह्रियन्ते इति अवहारः आध्रियन्ते इति अस्मिन् आधारः एति अस्मिन् इति आवाधायः इति एव प्रयोगः अत्र दर्शिताः। अग्रे तावत् यत् सूत्रं वर्तते उदको नुदके उदङ्को नुदके। उदङ्क इति निपातः निपातनात् भवति। अनुदक इति विषयश्चेत् धात्वर्थाः भवन्ति। उत्पूर्वकात् अंच धातोः घञ् प्रत्ययस्य निपातनं भवति। प्रश्नः भवति अत्र हलस्य इति सूत्रेणैव घञ् सिद्धः स्यात् पृथक्तया निपातनस्य का आवश्यकता इति तत्र वर्तते। उदके प्रतिषेधार्थम् अत्र इदं वचनं वर्तते। उदके इत्यस्य प्रतिषेधार्थम् अत्र वर्तेन तैलोदङ्कः इति प्रयोगः अत्र दर्शितः भवति। एवं अत्र विचार ननु च हलस्य इति सिद्धे कथं घञ् उदके प्रतिषेधार्थं तत् उदके इति रूपं न स्यात् उदङ्के इति रूपं स्यात् तदर्थम् एतत्।
अग्रे तावत् अत्र काशिका ग्रंथे विचारिता भवति अनुदक इति किम् अनुदके इति कथम् उदको दंचनः घ कस्मात् न भवति प्रत्युदाह्रियते विशेषाभाव विशेषर्थस्य अभाव तत्र भवति घय अपि थाथादि स्वरेण अन्तोदात्तः तत्र घय यद्यपि नित्यादि नित्य सूत्रेण आद्युदात्तः भवति घय प्रत्यांतः किन्तु थाथादि स्वरेण अन्तोदात्तः भवति तो एवं विचारः अत्र उदंको नुदके इति सूत्रे भवति अत्र भाष्यदृशा तत्र विचारयामः अत्र किमर्थमिदमुच्यते नहलसित्ये सिद्ध अत्र एतसूत्रस्य आवश्यकता हलसित् सूत्रेणैव तत् अत्रापि घय प्रत्ययस्य अनुदक इति वक्ष्यामि इह मा भूत् उदको दंचनः अत्र न भवेत् एतदर्थम् एतत्सूत्रं विद्यते अग्रे वर्तते उदंको नुदक ग्रहणानर्थक्यं च प्रायवचनात् यथा गोदोहनः प्रसादः इति उदंकः अनुदक ग्रहणं च अनर्थकम् अर्थात् अनुदक ग्रहण विषये उदंकः इति प्रयोगः यः भवतः साध्यते भवता तत् अनर्थकं वर्तते यतो हि घय अत्र न भवितुमर्हति घय कस्मात् न भवति प्रायवचनात् अत्र घय प्रत्यय न भवति गोदोहनः प्रसादनः इति यथा वर्तते गोदोहन इत्यत्रापि लुट् प्रत्ययः प्रसादः इत्यापि लुट् प्रत्ययः अत्रापि लुट् प्रत्ययः भवति एवं उदंकः अत्र घयवद् घोपि न भवति इति लुडेव भवति इत्यर्थः एवं रूपेण अत्र उचितं वर्तते अग्रे सूत्रं वर्तते खनो घ च अत्र खनो घ च इति सूत्रविषये काशिकाकारः वक्ति यत खन धातोः करणाधिकरणयोर् घ प्रत्ययः भवति चकारात् घ प्रत्ययो भवति यत आखनः आखानः यदा घ प्रत्ययः तदा आखनः इति भवति न एवं नारायण क्षमताम् अत्र आखनः आखनः अत्र खन धातोः अत्र ल्युट् प्रत्यय कृस्यति आखनः इति भवति घ प्रत्यय कृस्यति आखनः एवं तत्र खन धातोः घ प्रत्यय कृते सति आखनः इति घय प्रत्यय कृते आखानः तत्र अतुधायि सूत्रेण वृत्तिर्भवति अत्र ड इति प्रत्ययो भवति डो वक्तव्यः तेन आखा इति प्रयोगः भवति डर प्रत्ययो भवति डरो वक्तव्यः इति वार्तिकेन तेन आखरः इति रूपं भवति इक् प्रत्ययस्य विधानं भवति इको वक्तव्यते आखनिकः इति भवति इक् वको वक्तव्यः तो इक् वको वक्तव्यः इत्यतः आखनिक वकः इक वक इति तत्र वार्तिकेन प्रत्ययः एव तेन आखनिक वकः इति रूपं जायते अत्र एवं विचारः अत्र काशिका ग्रंथे एतस्मिन् सूत्रे समागतः अत्र तु केवलम् एतदेव वार्तिकम् अत्र वर्तते खनो ड डरे का वकाः इति एकमेव वार्तिकं यथा यतो हि तत्र वार्तिकत्रयं तत्र दत्तं वर्तते काशिका ग्रंथे अत्र वार्तिकारः एकमेव यथा खन धातोः ड प्रत्ययो भवति डर प्रत्ययः भवति इक् प्रत्ययः भवति इक् वक् प्रत्ययः भवति ड इत्यस्य आखः इति रूपं डर इत्यस्य आखरः इति रूपम् इक् प्रत्ययस्य आखनिकः इति रूपम् इक् वक् प्रत्ययस्य आखनिकवकः इति प्रत्ययः एवं रूपेण अत्र सोदाहरणाः अत्र सोदाहरणं व्याख्यानं खनो घ च इति सूत्रस्य अत्र सूत्रकार नारायण भाष्यकारेण विहितम् अग्रे सूत्रं वर्तते ईषद्दुः सुषु कृच्छा कृच्छार्थेषु खल् एतत् सूत्रस्य कः अर्थः एतत् विषये वयं काशिकग्रन्थं पश्यामः अत्र करणाधिकरणयोः इत्यस्य निवृत्तिर्वर्तते केवलं भावः इत्यर्थः एव अत्र वर्तते तेन ईषद्दुस् सु इत्येतेषु उपपदेषु कृच्छा कृच्छार्थेषु धातु अर्थात् कृच्छार्थे अकृच्छार्थे वर्तमानः यः धातु तस्मात् धातोः खल् प्रत्ययः भवति कृच्छ इति पदस्य कः अर्थः दुःखम् अकृच्छ इति पदस्य तत्र दुःखभिन्नं सुखम्
कृच्छम दुःखम तद्दुरः विशेषणं तद्दुर इति विशेषणात् तत्र वर्तते। एवं धातोः खल प्रत्ययः भवति, एवं तत्र उद्घोषः जायते। अग्रे तावत् अत्र विचारः भवति यत् यथा पूर्वमुक्तं दुःखं कृच्छ्रं दुःखं तद् दुरः इति विशेषणम् अकृच्छ्रं सुखं तद् इतरयोः विशेषणम्, अर्थात् तत्र ईषद्दुः इति भिन्नं यत् सु इति विशेषणं वर्तते। तो तत्र एवं जायते ईषत् करो भवता कटः, अत्र ईषत् पूर्वकात् क्री धातु अत्र खल प्रत्यय कृते ईषत् करः कटः इति भवति। एवं दुःखेन कृतः दुःकरः, तो सुखेन कृतः सुकरः। एवं ईषत् भोजः दुर्भोजः सुभोजः अत्रापि अत्र खल प्रत्ययः भवति। ईषद्दुषु इति किं कृच्छेण कार्यः कटः अत्र न भवति, अतः यत्र ईषद् भिन्नार्थे तत्र भिन्न तत्र उपपदम् आदाय अत्र कार्यं वर्तते। अतः क्री धातोः अत्र तत्र कार्यः एवं रूपेण अत्र ण्यत् प्रत्ययः भवति। हलो ण्यति सूत्रं कृच्छाकृच्छार्थेषु इत्येव तस्मिन् वर्तते, ईषत् कार्यः इत्येव तथापि ण्यत् प्रत्ययः वर्तते। अत्र खल इत्यत्र यः लकारः लित्यै सूत्रेण स्वरविधानार्थं लकारः स्वरार्थः खित् करणम् उत्तरत्र मुमर्थम्, अत्र मुम विधान मुमागम विधान अत्र ख प्रत्ययस्य चिन्तनं वर्तते। अग्रे तत्र कर्तिकर्मणो एवं क्षम्यताम्, अत्र भाष्यकारस्य चिन्तनं कथं वर्तते तत्र तावत् वयं पश्यामः। अज्भ्यां स्त्रीखलना अच् प्रत्यय अप्रत्यय इत्येताभ्यां तत्र स्त्रीखलनाः प्रत्ययाः भवन्ति, अर्थात् स्त्रियाम् इत्यस्य अधिकारी विहिताः प्रत्ययाः ते भवन्ति। ईषद्दुषु कृच्छाकृच्छार्थेषु खल इति सूत्रेण विहिताः ये प्रत्ययाः तस्य तत्र भवति। अज्भ्यां स्त्रीखलनाः भवन्ति विप्रतिषेधेन अज्भ्यां स्त्रीखलनाः प्रत्ययाः भवन्ति। अजपोरपवादः अतः एतत् खल प्रत्यय अयं खल प्रत्ययः अच् प्रत्ययस्य अप प्रत्ययस्य अबाधः भवति। तेन चयः लवः स्त्री प्रत्ययानाम् अवकाशः कृतिः ऋतिः इह उभयं प्राप्नोति चेत् स्तुतिः। तो खलः अवकाशः ईषद् भेदः सुभेदः, अजपोः स एव इहुभयं प्राप्नोति ईषच्चयः सुचयः ईषल्लवः सुलवः इति एवं रूपेण अत्र अयं व्यापारे तत्र विशेषः भवति। अत्र अग्रेपि विचारः भवति खलः अवकाशः यथा पूर्वमुक्तम् ईषद्भेदः सुभेदः अच् प्रत्ययस्य अप्रत्ययस्य तु स एव, अर्थात् पूर्वदर्शितः चयः लवः इति। अत्र इह उभयं प्राप्नोति ईषच्चयः सुचयः लवः सुलवः, अत्र खल प्रत्ययः भवति। एवं लुट् इत्यस्य अपवादः इदमप्रवश्यनः अजपोः तत्र चयः जयः लवः, अत्र ईषच्चय नारायण पलाशचयनः अविलवनः इत्यत्र उभयोः प्राप्तिर्भवति। स्त्रीखलनाः भवन्ति विप्रतिषेधेन, स्त्रियः खलनौ विप्रतिषेधेन, स्त्री प्रत्ययान्तात् खल प्रत्ययः अन प्रत्यय विषेधेन भवतः, तेन स्त्रियः खलनौ भवतः प्रतिषेधे स्त्री प्रत्ययानाम् अवकाशः कृतिः ऋतिः इति। एवं खलस्य अवकाशः वर्तते खल प्रत्ययस्य ईषद्भेदः सुभेदः, अत्र इह उभयं प्राप्नोति ईषद्भेदः सुभेदः इति। अग्रे तत्र एतस्मिन् विषये अनस्य अवकाशः इदं प्रवचनं स्त्री प्रत्ययानां स एव इह उभयं प्राप्नोति सक्तुधानि तिलपीडनी खलनौ भवतः पुरुषेन्द्र ईषद्दुषु एवं रूपेण एतस्य सूत्रस्य व्याख्यानं जातम्। अग्रे कर्तिकर्मणोः भूक्रियोः इति सूत्रविषये व्याख्यानं वर्तते। पूर्वं तत्र वयं काशिकाग्रन्थं पश्यामः। कर्तिकर्मणोश्च गोक्रियोः इति सूत्रे काशिकाकारेण किं चिन्तितम्,
अनन्तरम् एतस्य विषये वयम् अग्रे तत्र विचारं जानीमः। भवतेः करोति भूधातोः क्रीधातोश्च यथा संख्यं कर्तरिकर्मणे चोपपदे चकारात् ईषदादिषु च उपपदे धातुः खल प्रत्यय भवति। यथा ईषदाढ्यं भवं भवता तो आढ्यं भवता आढ्यं पूर्वक अत्र भूधातोः भवति अत्र खल प्रत्ययः तेन ईषदाढ्यं भवम् इति भवति। एवं दुराढ्यं भवतम् ईषदाढ्यंकरः स्वादु स्वाढ्यं कुरो देवदत्त इति एवं रूपेण एते प्रयोगाः काशिका ग्रन्थे दर्शिताः। कर्तिकर्णो भूक्रियोः इति सूत्रस्य अग्रे तत्र वार्तिकं भवति कर्तिकर्मणोश्च्यर्थयोरिति वक्तव्यम्। अर्थात् कर्तिकर्मणोश्च्यर्थयोः च्वर्थयोः अत्र ग्रहणं करोति। यमाभूत् स्वाढ्येन भूयते अतः च्वर्थानासीतः अत्र कार्यं प्रवर्तते। एवं काशिका ग्रन्थे विचारः समागतः। वयं तत्र पश्यामः भाष्यग्रन्थे तत्सूत्रविषये कीदृशं व्याख्यानं जातम्। अत्र भाष्यकारः कहते खल कर्तिकर्मणोश्च्यर्थयोः अर्थात् खल कर्तिकर्मणोश्च्यर्थयोः इति वक्तव्यं। खल प्रत्ययः कर्तिकर्मणोः च्वर्थयोः इति वक्तव्यम्। अनाढ्येन भवता ईषदाढ्येन शक्यं भवति ईषदाढ्यं भवं भवता एवं रूपेण तत्र ईषद् आढ्यपूर्वक अत्र भूधातोः खल प्रत्यय कृते सति ईषदाढ्यं भवम् इति भवति। एवं दुदाराढ्यं भवति स्वाढ्यं भवति भवम् इत्यत्रापि एते प्रयोगाः अत्र दर्शिताः वर्तन्ते। अग्रे तत्र वार्तिकं वर्तते कर्तिकर्मग्रहणं चोपद संज्ञार्थम्। अत्र कर्तृग्रहणं कर्मग्रहणं यद् वर्तते तर्हि अत्र उपपद्वति इति सूत्रेण उपपद संज्ञा स्यात्। नारायणं तत्रोपदं सप्तमीस्थम् इति सूत्रेण अत्र उपपदं स्यात् एतदर्थ वर्तते। कर्तृकर्मग्रहणं चोपद संज्ञार्थं द्रष्टव्यं तद्देश्यं विजानीयात् अभिधेयोरिति। तद्देशम् अभिधेयोः यत् कथनं वर्तते तद् आचार्य सुहृद्भूत्वान्वाचन्ते कर्तृकर्मग्रहणं च उपसंज्ञार्थम्। उपसंज्ञा विधानाय एतस्य ग्रहणं वर्तते। एवं अग्रे तत्र सूत्रं भवति अन्येभ्योऽपि दृश्यते। अन्येभ्योऽपि दृश्यते इति सूत्रस्य विषये काशिका ग्रन्थे कीदृशः विचारः तावत् पश्यामः। अत्र भाष्यकारः तत्र नारायण काशिकाकारः कथयति अन्येभ्योऽपि धातुभ्यः गत्यर्थेभ्यः छन्दसि विषये युज् प्रत्ययः दृश्यते सुदोहनाम् अकृणोत् ब्रह्मणे गाम्। अत्र अयं यः धातुः वर्तते अत्र सुपूर्वक दुह धातोः अत्र एक दुह धातोः अत्र सुपूर्वकात् दुह धातोः अत्र यीच प्रत्यय कृते सति स्थिरर्थे अत्र सुदोहना इति वदसोदनाम् अकृणोत् ब्रह्मणे काम सुवेदनाम् अकृणोत् ब्रह्मणे काम अत्रापि सुपूर्वक विद धातोः यीच प्रत्यय कृते सुवेदना इति रूपं जायते। भाषायां शाश युधि दृशि मृषि धृषि मृषिभ्यो युज वक्तव्य। भाषा विषय शास धातु युध धातु दृश धातु धृष धातु मृष धातु एभ्यः धातुभ्यः युच प्रत्ययः भवति। यथा दुःशासनः दुर्योधनः दुर्दर्शनः दुर्धर्षणः दुर्हर्षणः सर्वत्र एते सर्वे युज प्रत्ययान्तः वर्तन्ते। एवं रूपेण एतत्सूत्रस्य व्याख्यानं काशिका ग्रन्थे जातं। भाष्यकारस्तावत् कथयति भाषायां शास युधि दृशिभ्यो युज्। भाषा विषये तत्र शास धातोः युध धातोः दृश धातोः दृश धातोः एतेभ्यः धातुभ्यः अत्र युच् प्रत्ययः भवति। ईशादुषु एतेषु तत्र उपदेशसु तेन दुःशास्यते इति दुःशासनः दुर्योध्यते इति दुर्योधनः दुर्दृश्यते इति दुर्दर्शनः दुर्धृष्यते इति दुर्धर्षणः एते सर्वेपि शब्दाः युच् प्रत्ययान्तः वर्तन्ते। मृषेश्च मृष धातोः अपि तत्र युच् प्रत्ययस्य विधानं भवति। दुर्मृष्यते इति दुर्मर्षणः। इत्थम् अत्र एतस्य आण्डिकस्य
तत्र एतस्य तृतीयपादस्य प्रथमं यत् आह्निकं तदपि अत्र पूर्णताम् एति अद्यतनं यद् व्याख्यानं तदस्माभिः विहितम्। अग्रे तत्र आगामिनि दिने तत्र तृतीयाध्यायस्य तृतीयपादस्य द्वितीयाह्निकस्य विषये व्याख्यानं भविता। अत्र वयं तत्र विरमामः। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।